रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषु शिवतमा शिवं बभूव ते धनुः। शिवा शरव्या यातवतया नो रुद्रमृडया। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीली। यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवान् गिरित्रतां कुरु माहि पुंसि पुरुषैं जगत्। शिवेन वचसा त्वा गिरिशाच्चावदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक्। अहीगश्च सर्वा ऐञ्जम्भयन् सर्वा आश्रयातु धान्यः। असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वै शागुं हेड ईमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोर्जाम्। याश्च ते हस्त इषवः पराता भगवो वपा। अवतत्यधनुस्त्वगुं सहस्राक्षशतेषु ते। निशीर्य शल्यानां मुखा शिवो नः सुमना भव। विजन्धनुः कपर्दिनो विशल्यो बाणवागुम् उत। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। याते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्वायुधायानातताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुधिस्तवारे अस्मन्निदेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये। नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये। नमो नमः सस्पिञ्जराय त्रिशीमते पतीनां पतये। नमो नमो बभ्रुषाय विव्याधिनेम्नानां पतये। नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये। नमो नमो भवस्य हेत्यै जगतां पतये। नमो नमो रुद्रायातताविने क्षेत्राणां पतये। नमो नमः सूताय हन्त्याय वनानां पतये। नमो नमो रोहिताय स्थपतये वृक्षाणां पतये। नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये। नमो नमो भुवन्तये वारिवस्वृताय औषधीनां पतये। नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये। नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये। नमो नमः ककुभाय निषङ्गिने सेनानां पतये। नमो नमो निषङ्गिन शिशुधिमते तस्कराणां पतये। नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये। नमो नमो निचेरवे परिचरायारण्यानां पतये। नमो नमः श्रीकाविभ्यो जिगागुंसभ्यो पुष्णतां पतये। नमो नमो सिमर्
शिशुमभ्यो नक्तञ्चरद्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय गुरुञ्चानां पतये नमो नमः शिशुमभ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो चाकृद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो श्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो मीरुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्ध्वये च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावभिन्धते च नमो वर्णिने च वरुतिने च नमो बिल्लिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय चावट्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेघ्याय च विद्युद्याय च नमः ईन्द्रियाय चातप्याय च नमो वाट्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च ॐ हर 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 ॐ नमः सोमाय च
च रुद्राय च नमः साम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्तीर्त्याय च कूर्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः षष्ट्याय च फेण्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपद्याय च नमः किंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः सल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वह्निकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्भकेभ्यो नमः आमीभकेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित येषां पुरुषाणाम् येषां पशूनां माधेर्मारोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनु शिवा विश्वाहवेशजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयवीराय प्रपरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृति क्षयवीराय नमसा विधेमते यच्छञ्चयोश्च मनुराय चेपिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमानमुक्षितम् मानोवतीः पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदेर्हविष्मन्तो नमसा विधेमते आराते गोघ्न उदपूरुषग्ने क्षयवीराय सुन्नमस्मेते अस्तु रक्षा च नो अनिति च देव गृह्यता च नः शर्म यच्छद्विपर्हाः स्तुहि श्रुतं गर्तसदयुवानं मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणत्तु परित्वेषस्य दुर्मतिरघायोः अवस्त्यामकवध्यस्तनुष्वमीड्वस्तोकायतनयाय मृडया मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निकाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रता बाहुवोस्तव हेतयः तासामीशानो भगवः पराशीनामुकाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषां सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि
नीलग्रीवाशितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाशितिकण्ठा दिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकाशः कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पतां पथिरक्षय ऐलवृतायव्युतः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः यः एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुंसहस्रयोजने बधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या ये एन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यद्विष्णो यश्च नो वेष्टितं वोजम्हे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु ये ते सहस्रमयुतं पाशा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्टुहि यस्विषुः सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेसौ मनसाय रुद्रन्नमोभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वदेशजोऽयं शिवाभिमर्शनः ॐ शान्ति शान्ति शान्तिः अग्ना विष्णु सजोषसे मा वर्धन्तु मां गिरः द्युम्नैर्वाजेभिरागतम् वाचश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे नीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे धनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थानि च मे परुगुंषि च मे शरीराणि च मे ज्येष्ठं च आधिपत्यं च मे मन्युश्च मे भामश्च मे वश्च मे वश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वश्मा च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे कृषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुखं च मे सुपतं च मरुद्धं च मरुद्धिश्च मे कृतं च मे कृत्तिश्च मे मतिश्च मे सुमतिश्च मे
क्षञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे भर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे श्रीरञ्च मे रयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुषा च मे सुदिनञ्च मे ऊर्च मे सुहृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे शक्तिश्च मे सपीतिश्च मे ऋषिश्च मे वृष्टिश्च मे जैत्रञ्च औद्भिद्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कूयवाश्च मे नैश्च मे शुच्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्राश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्कवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे प्रपुश्च मे श्यामञ्च मे लोहञ्च मे ग्निश्च आपश्च मे वीरुधश्च ओषधयश्च मे कृष्णपच्यञ्च मे कृष्णपच्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुश्च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च एमश्च इतिश्च मे गतिश्च मे अग्निश्च इन्द्रश्च मे सोमश्च इन्द्रश्च मे सविता च इन्द्रश्च मे सरस्वती च इन्द्रश्च मे पूषा च इन्द्रश्च मे बृहस्पतिश्च इन्द्रश्च मे मित्रश्च इन्द्रश्च मे वरुणश्च इन्द्रश्च मे त्वष्टा च इन्द्रश्च मे धाता च इन्द्रश्च मे विष्णुश्च इन्द्रश्च मे श्विनौ च इन्द्रश्च मे मरुतश्च इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च इन्द्रश्च मे अन्तरिक्षं च इन्द्रश्च मे द्यौश्च इन्द्रश्च मे दिशश्च इन्द्रश्च मे मूर्धा च इन्द्रश्च मे प्रजापतिश्च इन्द्रश्च मे अग्निश्च मे रश्मिश्च मे लाभ्यश्च मे विपतिश्च उपागुंश्च मे दर्यामश्च ऐन्द्रवायवश्च मे मैत्रा वरुणश्च आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्री च आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च ऋतुग्रहाश्च मे त्रिग्राह्याश्च ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुद्गीयाश्च मे माहेन्द्रश्च आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पाग्नीवतश्च मे आर्योजनश्च मे इद्मश्च मे वर्हिश्च मे वेदिश्च मे तिष्णीयाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च उपरवाश्च मे ऋषभणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतवृच्च आधवनीयश्च आग्नेयीध्रं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे वभृतश्च मे स्वगाकारश्च मे
अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च ऋतुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहत्कृतन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे द्वितीयवाच्च मे द्वितीयवी च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यवी च मे पष्ठवाच्च मे पष्ठवी च म उक्षा च मे वशा च म वृषभश्च मे वेहच्च मे नड्वाई च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रयज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे षोडश च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चाप्निचश्च क्रतुश्च सुवश्च मूर्धाश्च व्यश्रियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च ॐ शान्ति शान्ति शान्तिः ॐ यदक्षरपरभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर हरिः ॐ तत्सत् श्री साईश्वरार्पणमस्तु स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीमहीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः जय गणेश विघ्न विनाशका जय गणेश विघ्न विनाशका
दुःखभञ्जना शुभदायक दुःखभञ्जना शुभदायक हे आदिपूज्य गजानना हे आदिपूज्य गजानना गजानना शुभानना गजानना शुभानना लंबोदर पाप निखंडना लंबोदर पाप निखंडना विघ्नेश्वर भव दुःख नाशना विघ्नेश्वर भव दुःख नाशना दुःख भञ्जना शुभदायक दुःख भञ्जना शुभदायक दुःख भञ्जना शुभदायक जय गणेश विघ्न विनाशक दुःख भञ्जना शुभदायक हे आदिपूज्य गजानना गजानना शुभानना लंबोदर पाप निखंडना विघ्नेश्वर भव दुःख नाशना दुःख भञ्जना शुभदायक दुःख भञ्जना शुभदायक दुःख भञ्जना शुभदायक जय गणेश विघ्न विनाशक शीतलचरणं कोमलचरणं मञ्जुलचरणं मम गुरुचरणं शीतल
कोमलचरणं कोमलचरणं मञ्जुळचरणं मम गुरुचरणं मृदुलचरणं अनुग्रहचरणं सद्गुरुचरणं सदा स्मरामि प्रेमदाता साई गुरुनाथा पवनचरणं सदा भजामि पावनचरणं सदा भजामि शीतलचरणं कोमलचरणं मञ्जुळचरणं मम गुरुचरणम् गरुडवाहना नारायणा गरुडवाहना नारायणा हे शेषशयना नारायणा हे शेषशयना नारायणा गरुडवाहना नारायणा श्रीलक्ष्मी रमणा नारायणा श्रीलक्ष्मी रमणा नारायणा हरि ओम नारायणा हरि ओम नारायणा गरुडवाहना नारायणा हे शेषशयना नारायणा गरुडवाहना नारायणा श्रीलक्ष्मी रमणा नारायणा श्रीलक्ष्मी रमणा नारायणा हरि ओम नारायणा हरि ओम नारायणा गरुडवाहना नारायणा Remind me, my Lord, remind me, my Lord, remind me, my Lord, who I am. Remind me, my Lord, remind me, my Lord, remind me, my Lord, who I am. Remind me, my Lord, remind me, my Lord, remind me, my Lord, who I am. Remind me, my Lord, remind me, my Lord, remind
भक्तों ने है आज पुकारा, आना होगा तुम्हें। भक्तों ने आज पुकारा, आना होगा भक्तों ने है आज पुकारा, आना होगा तुम्हें। भक्तों ने आज पुकारा, आना होगा साईं बाबा, साईं बाबा दर्श दिखाओ हमें। साईं बाबा, साईं बाबा दर्श दिखाओ साईं बाबा, साईं बाबा दर्श दिखाओ हमें। साईं बाबा, साईं बाबा दर्श दिखाओ माता पिता तुम साईं हमारे, माता तुम साईं हमारे, बंधु सखा तुम साईं हमारे। तुम साईं हमारे, भव सागर से पार उतारो जीवन के रखवाले। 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 जीवन दाता, जीवन दारो अब तो जीवन हारे। जीवन दाता, जीवन दारो अब तो जीवन हारे। जीवन दाता, जीवन तारो अब तो जीवन हारे। जीवन दाता, जीवन दारो अब तो जीवन हारे। साईं बाबा, साईं बाबा दर्श दिखाओ हमें। साईं बाबा, साईं बाबा दर्श दिखाओ साईं बाबा, साईं बाबा दर्श दिखाओ हमें। साईं बाबा, साईं बाबा दर्श दिखाओ भक्तों ने है आज पुकारा, आना होगा तुम्हें। भक्तों ने आज पुकारा, आना होगा साईं बाबा, साईं बाबा दर्श दिखाओ हमें। साईं बाबा, साईं बाबा दर्श दिखाओ माता पिता तुम साईं हमारे, तुम साईं हमारे, बंधु सखा तुम साईं हमारे। तुम साईं हमारे, भव सागर से पार उतारो जीवन के रखवाले। भव सागर से पार उतारो जीवन के रखवाले। जीवन दाता, जीवन तारो अब तो जीवन हारे। जीवन दाता, जीवन तारो अब तो जीवन हारे। साईं बाबा, साईं बाबा दर्श दिखाओ हमें। साईं बाबा, साईं बाबा दर्श दिखाओ साईं बाबा, साईं बाबा दर्श दिखाओ हमें। साईं बाबा, साईं बाबा दर्श दिखाओ साईं बाबा दर्श दिखाओ। साईं बाबा दर्श दिखाओ। साईं बाबा दर्श दिखाओ।
पुकारा आना होगा तुम्हें।
Narayana
ಸುಂದರವದನಿ ಸುಗುಣ ಮನೋ ಸುಂದರವದನಿ ಸುಗುಣ ಮನೋ ಮಂದಹಾಸಮುಖ ಶಶಿವದನಿ ಸುಂದರವದನಿ ಸುಗುಣ ಮನೋ ಚಂದನ ಕುಂಕುಮ ಅಲಂಕೃತ ವದನಿ ಚಂದನ ಕುಂಕುಮ ಅಲಂಕೃತ ವದನಿ ಸಾಯಿ ಮಹೇಶ್ವರಿ ರಾಜರಾಜೇಶ್ವರಿ ಸಾಯಿ ಮಹೇಶ್ವರಿ ರಾಜರಾಜೇಶ್ವರಿ ಸುಂದರವದನಿ ಸುಗುಣ ಮನೋ ಮಂದಹಾಸಮುಖ ಶಶಿವದನಿ ಚಂದನ ಕುಂಕುಮ ಅಲಂಕೃತ ವದನಿ ಸಾಯಿ ಮಹೇಶ್ವರಿ ರಾಜರಾಜೇಶ್ವರಿ ಸಾಯಿ ಮಹೇಶ್ವರಿ ರಾಜರಾಜೇಶ್ವರಿ ಓಂ ಶಕ್ತಿ ಓಂ ಶಕ್ತಿ ಓಂ ಓಂ ಶಕ್ತಿ ಓಂ ಓಂ ಶಕ್ತಿ ಓಂ ಓಂ ಶಕ್ತಿ ಓಂ ಶಕ್ತಿ ಓಂ ಶಕ್ತಿ ಓಂ ಶಕ್ತಿ ಓಂ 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 ಶಕ್ತಿ ಓಂ ಓಂ ಶಕ್ತಿ ಓಂ ಓಂ ಶಕ್ತಿ ಓಂ ಶಕ್ತಿ ಸುಂದರವದನಿ ಸುಗುಣ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्ति शान्ति शान्तिः I came to Swami fold in 1966. My mother took me, but I did not go to Puttaparthi, but she was forced me to go. Then what happened in 1967, my wife's sister, elder sister was in Anantapur. Her husband was DMO, District Medical Officer. And Swami was visiting Anantapur for the purchase of lands for the Mahila College. At that time, the DMO invited Swami for lunch. Swami said he is coming. So his wife, that is my wife's
elder sister telephoned to my wife, Swami is coming here, why don't you come? And she was ready to go. And she asked me to come. I said, I'm not coming. I'm not coming, I said. Then what happened? Then my brother-in-law, he telephoned to me, sir, please come. You cannot come alone. You have to go be with them. Then I said, okay, it's all right, what to do. So, but on one condition, I'll come there. I will not salute. I will not do all obedience, Pada Namaskar, all those things, nothing for me. Okay, come. And my father-in-law was the UPSC chairman in Delhi. He also telephoned to me, please come. I said, okay, I'm coming. So when Swami was about to come at about 11:30, so I was playing with the children with cricket. They said, Swami is coming another 10 minutes, please come, please stand here. I said, what should I do? What should I had nothing to do, no role to play. No, at least you stand. Because you happen to be the husband of Saundarya. Okay, I just stood there. So Swami came. First time, we saw in 66, but here, first time so close. Then he looked at me and smiled. When he looked at me and smiled, I had to bend down my head slowly like this. And he went inside. Again I lifted my head and I was wondering why did I bend down my head? Something wrong. Next time let him come. Then I will not bend down. Whereas I was thinking on these lines, Swami immediately came again. He looked at me and again I had to bend down my head. Not I had to, automatically it bent down by itself. Then I was wondering, what is this? This is a magic or mesmerism? What is this? Then on that day, previous night, Harish was a 4-year-old boy at that time. He was not well. He was fever. And his mother, fever, what to do? I said, you are in the DMO's house. DMO has got 100 doctors. Why did you ask your mother-in-law? What is he asking me? Because I don't know anything. So she was a little, not happy with my answer. So I said, don't disturb me, I'm sleeping. I shouted at her. So morning, 6:30, Swami was coming for breakfast. So at breakfast when she was coming, and first thing he saw, why did you fight with your wife? He said. I was just wondering, open my eyes, open my mouth. Oh, you are thinking that, how do you know? I said, yes. You are also thinking, your brother-in-law told me. Yes. No. Then how did you know? I said. At that time, I did not even understand my Swami, as if he is equal to me, something like that. Then, I was there. Where? In the room. How can it be? How? See, your son was wearing this kind of a shirt, you are wearing this kind of a shirt, photo was there, bureau was there, selfie is there. You are explaining the entire room. I just wondering, we could not answer anything. Then I said, okay, I had to agree, whether I like it or not. Then he went away. Even then I was not with Swami. No, I did not want to call him Swami. Then one day, food, they used to, one day I was hungry. I said, I want to have some food. No, Swami is there. Only after Swami only you should take lunch. Then I wanted to ask Swami, please allow me to have my lunch. So I went inside the room. When I entered the room, Bangaru, you have it, you are hungry, you have it. Then I'll come later because I'm expecting a couple from Paris, they're coming. I said, okay, Swami gave permission, food. They said, no, even he gave permission, you will not be given food, wait. Then again I went back to the Swami. You see white people, the poor people, white from Paris, 2 pair is coming. You go on. So I came out, he saw a taxi coming inside. I simply went there as if I knew everything. Are you coming from Paris? I said, yes, yeah. They said, I said, okay. The waiter told Swami, all right, let them come in. So I have sent them in. I thought 5 minutes, 10 minutes, 20 minutes. I was feeling hungry.
Then what to do? And I was just thinking what was going on inside. And they were actually shedding tears. And Swami was putting his two hands on their heads. So I thought, oh, something went wrong somewhere. I kept quiet. Then they came back, and I saw the lady having a big chain with cross. And the other one, the husband has got a ring. And they went away. Swami lunch. I was all seated. Still, I was, what do you call that, adamant. I took my hand like this. Amy. They do not know English. You do not know French. What language did you speak? This is the question. Swami, noti maatalu vereina atma bhasha okate kada. That is, whatever the language of the tongue, the language of the heart is the same. So my heart and his heart talks. No further questions. Afterwards, I could not ask any further questions. I kept quiet. Then, after 2-3 days, and I was using a Mercedes car at that time. Then why can't Swami go in your car? Yes, you take it. I said, no, you have to drive. All right, I drove in the car and somebody was seated where to go and they were showing. And Swami used to talk about poor people, helping poor, needy. So I was a little taken aback all this thing. Then one day he came and sat in the car. Let's go. And we went. And after Anantapur is a small town in those days, then we went out of the city limit. Then we were going in the state railway road. Where? Go, he said. So we were simply driving the car without knowing anything. Then after 30 kilometers, there was a big banyan tree. On the right side, there is a board road, mud road. You go in this road. I said, okay. I went in this road. There was a banyan tree. Under the banyan tree, there is a cobbler. He's stitching his slippers. So when the car went near to him, I said, stop it. Then he removed the glass. I said, that means I have come. And that fellow said, oh, you have come, please come. And he started running towards his home. The car, please go. So I was wondering, what is this? He's a cobbler and Swami is asking him. And that fellow says, as if he knows everything. Then I said, no, this is something wrong. Why should I bother? Let us drive the car. Then after some time, you stop the car, you ask him to sit next to you because he's running. I said, okay, Swami. Then, in those days, in the villages, there are two kinds of colonies in the village. One is Agraharam colony, other is scheduled colony. So he's a scheduled man, scheduled caste man. So car went to the scheduled colony. And scheduled colony means you see all the smell, bad odor and all those things. Car is stopped. And that fellow, that cobbler, Swami, please come. I said, Swami went inside. I was wondering, what is this? He is unnecessarily going here. And then I kept quiet. One pillow, please call him, he said. Call that man. Swami is calling you inside. So I also went in. There's no other go. Then that fellow, they're all mud floor and in a cow dung floor. And Swami said, please sit down, Swami. Where to sit? And he put an old mat, half torn and all those things. He sat there. I was standing. When I was standing, then what happened? Then what to do, how long we are going to be here? Then immediately he asked, Swami, can I give you some drink? Yes. What? Buttermilk. Okay. So I thought, what is buttermilk? What sort of water, whether there's no government water is there, maybe from a well or from a lake. And how can you take that kind of a water used in buttermilk? And how can I take, my God, we should not take it. Then what happened? Vadiki kavalante, vadu koncham glass, he said. He also wants it. He gave me a glass of buttermilk. Then I had no other go except to accept it. Then when I accepted it, I was wondering, oh my God. Om Jai Jagadish Hare Swami Satya Sai Hare Bhakta Jana Samrakshaka
परमं पवित्रं भावाविभूतिं परमं विचित्रं लीलाविभूतिं परमार्थ इष्टार्थमोक्षप्रदानं भावाविभूतिम् इदमाश्रयामि परमं पवित्रं भावाविभूतिं परमं विचित्रं लीलाविभूतिं परमार्थ इष्टार्थमोक्षप्रदानं भावाविभूतिम् इदमाश्रयामि परमं पवित्रं भावाविभूतिं परमं विचित्रं लीलाविभूतिं परमार्थ इष्टार्थमोक्षप्रदानं भावाविभूतिम् इदमाश्रयामि भावाविभूतिम् इदमाश्रयामि साई भावाविभूतिम् इदमाश्रयामि साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वप्रचोदयात्
साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वप्रचोदयात्। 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 ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वप्रचोदयात्। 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 साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वप्रचोदयात्।